संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। नमस्कारः सर्वेभ्यः। अनुवाद लेखन प्रशिक्षण कार्यशालायाः अस्मिन् सत्रे वयं सरलमानक संस्कृतस्य परिचयः आवश्यकता च इति विषयम् अधिकृत्य किञ्चित् चर्चां कुर्मः। न पठामः, किञ्चित् चर्चां कुर्मः। सर्वादौ अहं ज्ञातुम् इच्छामि किं नाम संस्कृतं। भवन्तः संस्कृतम् इत्यनेन किं जानन्ति? संस्कृतं किम्? कोऽपि वक्तुं शक्नोति? संस्कृतम् इत्युक्ते किम्? संस्कृतम् इत्युक्ते किम्? अत्र टू वे भविष्यति खलु। अहम् एकाकी एव न वदामि। वदतु। साधु। परिमार्जितं, परिष्कृतं, शुद्धं या भाषा अस्ति सा भाषा अस्ति संस्कृत भाषा। संस्कृतं परिष्कृतं है ना, परिमार्जितं, विशुद्धं, शुद्धं तद् भवति संस्कृतं। तादृशी यदि काचित् भाषा अस्ति तर्हि सा भाषा अस्ति संस्कृत भाषा। अधुना अद्य यत् वयं पठिष्यामः अस्मिन् सत्रे किं किं वयं पठिष्यामः तद् अत्र वदामि। सर्वादौ संस्कृतभाषायाः स्वरूपं किम्? सरलमानक संस्कृतं किम्? सरलमानक संस्कृतस्य स्वरूपं किम्? तत्र परम प्राथमिक स्तरः कः, अल्प प्रगत स्तरः कः, प्रगत स्तरः कः, अन्ते च विषयानुगुणं सरलमानक संस्कृतस्य आवश्यकता का। एवं चतुर्षु बिन्दुषु वयम् अत्र चर्चां कुर्मः। सर्वादौ संस्कृत भाषायाः स्वरूपं किम् इदानीं लभ्यते। अधुना अष्टविधा संस्कृत भाषा लभ्यते। संस्कृतेन वयं किं जानीमः? संस्कृतेन जनानां परिचयः कीदृशः अस्ति है ना, तत्सर्वम् इदानीम् अत्र पश्यामः। यथा वयं द्रष्टुं शक्नुमः, एका भाषा भवति वैदिकी भाषा, दुर्गम संस्कृतम् इति वक्तुं शक्नुमः है ना। प्रायः अस्माकं ये वैदिकाः सन्ति ते अत्र प्रयोगं कुर्वन्ति। भाषा एषा संस्कृतभाषा एव अस्ति। अत्र मन्त्रम् अस्ति, उदात्तानुदात्त स्वरितानां प्रयोगः अस्ति है ना। सर्वे न वक्तुं शक्नुमः। अस्मादृशाः संस्कृतज्ञापि यथा रजनीश महोदय वैदिकः पठति तथा वयं पठितुं न शक्नुमः उदात्तादिभिः। तर्हि एका संस्कृता भवति वैदिक संस्कृतं, दुर्गम संस्कृतम् इति वयं वक्तुं शक्नुमः। एकं संस्कृतं भवति कठिन संस्कृतम्। उपनिषदां संस्कृतं यद् भवति तत् कठिन संस्कृतं। द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते इत्यादि है ना। अस्य अर्थः किंचित कठिनः अस्ति। अतः कठिन संस्कृतम् अपि अस्माकं संस्कृत वाङ्मये विद्यते। तृतीय संस्कृतं भवति जटिल संस्कृतं। यथा बाणभट्टस्य वयं जानीमः, संस्कृत वाङ्मये बाणभट्टस्य स्थानं कीदृशम् अस्ति। बाणभट्टस्य नाम श्रुत्वा एव स्वेदः आगच्छति खलु अस्माकं है ना। तर्हि बाणभट्टस्य संस्कृतं पश्यतु। तस्य च राज्ञः कलिकाल भय पुञ्जी भूतकृत युगानुकारिणी त्रिभुवन प्रसव भूभिरिव विस्तीर्ण एवं बहु क्लिष्टा भाषा अस्ति। एतादृशी भाषा बाणभट्टस्य जटिल संस्कृतं भाषा इति वक्तुं शक्नुमः। एका भाषा भवति शिरोभ्रामक संस्कृतं भवति, न्यायस्य भाषा। प्रकारता निरूपित समवाय संबन्धावच्छिन्नैकत्वावच्छिन्न इत्यादिकं पश्यतु। अत्र अस्माकं केचन विद्वांसः सन्ति, ते एतादृशीं भाषां वदन्ति है ना। ये अस्मादृशाः संस्कृतं ये जानन्ति अस्मादृशाः
तेपि अत्र तेषामपि शिरोभ्रमः भवति खलु, है न? वयमपि तथा वक्तुं न शक्नुमः, किन्तु केचन विद्वांसः भवन्ति, ते एतादृशीं संस्कृतभाषां वदन्ति। नैयायिकाः भवन्ति अथवा ये दार्शनिकाः भवन्ति, ते वदन्ति, किन्तु अहम् अत्र शिरोभ्रामकसंस्कृतम् इत्येव वदामि। पुनः पञ्चमं संस्कृतं भवति सरलसंस्कृतं कालिदासस्य। ओहो, अभिज्ञानशाकुन्तलं पठतु खलु, है न? पातुं न प्रथमं व्ययस्यति जलं युष्मास्वपीतेषु या। एवं बहु सरलं, पठित्वा एव ज्ञानं भवति खलु। यतोहि अत्र वैदर्भी शैली अस्ति, पुनः प्रसादगुणः अस्ति, अतः सरलसंस्कृतं, किन्तु काव्यशैली अस्ति, अतः कालिदासस्य उत्तमा शैली अत्र वर्तते। पुनः एकं संस्कृतं भवति सुगमसंस्कृतं, तत्र व्यासस्य, है न? व्यासः इत्युक्ते कः अत्र? वेदव्यासः। वेदव्यासस्य संस्कृतम् अत्र वयं द्रष्टुं शक्नुमः। यद्यपि काव्यम् अस्ति, किन्तु किञ्चित् कालिदाससदृशं सारल्यं नास्ति अत्र, किञ्चित् कठिनता अस्ति। व्यासस्य संस्कृतं किञ्चित् भिन्नम् एव संस्कृतं विद्यते। पुनः एकं भवति सरलसंस्कृतं, यत् अद्यतनीया गुरवः प्रायः पठन्ति, वयं सर्वे संस्कृतं वदामः, अत्र यत् संस्कृतं पाठ्यते, पुनश्च अस्यां कार्यशालायां वयं यस्यां भाषायाम् अनुवादं कर्तुम् अत्र समागताः, सा भाषा अस्ति एषा सरलसंस्कृतमिति। मम विद्यालयस्य भवनम् अतिसुन्दरम् अस्ति, विद्यालयस्य परिसरः विशालः अस्ति, अतीव सरलम्। एतादृशी संस्कृतभाषा एव अत्र पाठ्यते, बोध्यते, तदेव। पुनः एका अन्तिमा भाषा भवति संस्कृतमध्ये खिचड़ी संस्कृतम् इति वदामः खलु, है न? अद्यतनीया ये खलु जुगाडु छात्राः भवन्ति खलु, ते वदन्ति खिचड़ी संस्कृतम्। अरे भवतः रूम् कुत्र अस्ति, ए मां डिस्टर्बं मा करोतु इति एवं वदन्ति जनाः, है न? शृणु, तत्र एक नालाः अस्ति, तत्र पार्श्वे एक लट्ठा भवति इति एवं वदन्ति। तर्हि एतादृश संस्कृतं वदन्ति, परन्तु संस्कृतस्य स्वरूपमेव अत्र नास्ति। एतस्य उच्यते खिचड़ी संस्कृतं, है न? एतत् न वक्तव्यम्। एवं अष्टविध संस्कृतम् अस्ति। अष्टविध संस्कृतेषु वयम् अत्र किं संस्कृतं पठामः? सरलसंस्कृतं, नाम सरलमानकसंस्कृतं, है न? प्रथम वैदिकसंस्कृतं न पठामः, पुनः नैयायिकसंस्कृतं न पठामः, तत्सर्वं न पठामः, तस्य प्रशिक्षणमपि अत्र नास्ति। अत्र प्रशिक्षणं कस्य अस्ति? सरलमानकसंस्कृतस्य। अतः तदेव अत्र पठामः। तर्हि सरलमानकसंस्कृतं किं? सर्वादौ बुद्धौ अयमेव प्रश्नः आयाति, यत् सरलमानकसंस्कृतं किम्? तर्हि अत्र वक्तुं शक्नुमः सरलं मानकं च संस्कृतं सरलमानकसंस्कृतम्। अर्थात् यत् संस्कृतं सरलमपि स्यात्, पुनः मानकमपि स्यात्, तत्र मानकमपि स्यात्, तत् संस्कृतं सरलमानकसंस्कृतं भवति। किं नाम सरलं नाम किम्, अथवा सरलसंस्कृतं किं? पश्यतु, अत्र सरलमानकसंस्कृतम् इति लिखितमस्ति। अत्र संस्कृतं पदम् अन्तदीपकम् अस्ति, तस्य योजनं सरलशब्देन सह अपि कुर्मः, मानकशब्देन सह अपि कुर्मः। तर्हि सरलसंस्कृतमपि स्यात्, पुनः मानकसंस्कृतमपि स्यात्, तदेव अस्माकं सरलमानकसंस्कृतं भवितुम् अर्हति। तर्हि सर्वादौ सरलसंस्कृतं किम् इति मनसि आगच्छति। सरलसंस्कृतम् इत्यनेन किं वक्तव्यम् अत्र अथवा को अभिप्रायः सरलसंस्कृतम् इत्यनेन? तर्हि वयं वक्तुं शक्नुमः अतीव सरलशब्देनैव, येन संस्कृतेन श्रोता वक्तुः अभिप्रायम् अवगन्तुं शक्नोति, तावदेव, है न? सरलं, येन संस्कृतेन श्रोता वक्तुः अभिप्रायम् अवगन्तुं शक्नोति।
इत्युक्ते ये संस्कृतं जानन्ति तेपि जानीयुः, ये संस्कृतं न जानन्ति तादृशाः अपि जनाः यदि संस्कृतं शृण्वन्ति तर्हि ते संस्कृतं श्रुत्वा अवगच्छेयुः। ओहो, ये क्या बोल रहे हैं, समझ में आ गया मुझे। तादृशी या भाषा भवति, है ना, तत् सरल संस्कृतम् इत्युच्यते। अस्माकं प्रोफेसर YS रमेश महोदयानां तत् संस्कृतं शृण्वन्तु, अतीव सरलं। ये संस्कृतं न जानन्ति खलु, अस्माकं प्रायशः अत्र संगोष्ठी सम्मेलनं भवति, तत्र कार्यालय कर्मचारिणः अपि उपविशन्ति, आधुनिक विषयज्ञाः अपि उपविशन्ति, ते सर्वे सम्यक्तया अवगच्छन्ति। तत्र कोऽपि एवं न वदति यत् महोदय एक बार आप हिंदी में भी समझा दी। किमर्थं? यतोहि अत्र सारल्यम् अस्ति। तादृशं सारल्यं यत् अभिप्रायम् आचार्यस्य यद् भवति तत् वयम् अवगन्तुं शक्नुमः। तत्र सरल संस्कृतम् इति वयं वक्तुं शक्नुमः। पुनः मानकपदेन किं स्वीकर्तव्यं? मानकसंस्कृतम् इत्युक्ते किं? तर्हि मानकपदेन अत्र उच्यते पाणिनीयपद्धत्या सम्मतम् एव संस्कृतं मानकसंस्कृतं भवति। इत्युक्ते व्याकरणानुसारं यत् संस्कृतम् अस्ति तत् मानकसंस्कृतम् अस्ति। अस्माकम् अस्मिन् संस्कृते सरलता तु अस्ति, किन्तु अशुद्धता नास्ति खलु, है ना। केचन वदन्ति ओ अतीव सरलं संस्कृतं वदति, एषः विद्वान् नास्ति। अरे, कस्यापि विदुषः परिचयः साधुत्वेन असाधुत्वेन भवति खलु। अस्माकं सरलमानकसंस्कृतं यदस्ति तत्र असाधुत्वं किमपि नास्ति, यतोहि मानकम् अत्र अस्ति। मानकपदेन पाणिनीयपद्धत्याः अष्टाध्यायी पद्धत्या सम्मतमेव संस्कृतम् अस्ति। अत्र कारकस्य नियमाः भवन्तु, तद्धितनियमाः भवन्तु, कृदन्तनियमाः भवन्तु, सर्वे नियमाः अत्र अस्माभिः अनुस्रियन्ते। अतः पाणिनीयपद्धत्या सम्मतमेव संस्कृतं मानकसंस्कृतम् इति उच्यते। एवं सरलसंस्कृतं मानकसंस्कृतम् इति। पुनः मानकसंस्कृते प्रादेशिकभाषायाः अनपेक्षितः प्रभावः न भवति। प्रायः किं कुर्वन्ति, सरलसंस्कृतं ये वदन्ति तत्र प्रायः प्रादेशिकभाषायाः अपि प्रभावो भवति। सौन्दर्यीकरणम् इति, अरे अयं शब्दः संस्कृतभाषायाः नास्ति, तर्हि अत्र मानकत्वं नास्ति। तद्वदेव बाजारीकरणम् इति वदन्ति केचन मध्ये मध्ये, किन्तु अत्र मानकत्वं नास्ति, सरलं तु अस्ति। अतएव मानकत्वम् अपि स्यात् अस्माकं संस्कृते। वयं तथा संस्कृतं वदामः येन एकमपि अत्र एकापि अशुद्धि अत्र न स्यात्। एवं सरलमानकसंस्कृतविषये वयम् अत्र ज्ञातवन्तः। अधुना सरलमानकसंस्कृतस्य स्वरूपं किम् इति तृतीयं बिन्दुम् अत्र अनुसरामः। सरलमानकसंस्कृतस्य स्वरूपं किं? तर्हि अहम् उक्तवान्, परमप्राथमिकस्तरः, अल्पप्रगतस्तरः, पुनः प्रगतस्तरः, त्रिषु स्तरेषु सरलमानकसंस्कृतस्य परिचयो भवति। तर्हि सर्वादौ परमप्राथमिकस्तरः कः भवति? तर्हि तस्मिन् विषये अत्र वयं द्रष्टुं शक्नुमः। सारल्यम् अस्ति सर्वत्र, शब्देषु सारल्यं, पुरुषेषु सारल्यं, वचनेषु सारल्यं, विभक्तिविषये सारल्यं, कालेषु सारल्यं, लकारेषु सारल्यं, पुनश्च धातुषु सारल्यं। वयं सरलं पठामः, सरलसंस्कृतं पठामः, अतः सर्वत्र सारल्यं कृतम् अस्माभिः। कथं, कुत्र कुत्र कथं विहितं सारल्यं तदत्र वयं क्रमशः पश्यामः। यथा सर्वप्रथमं शब्देषु सारल्यं। शब्दाः वयं सर्वे जानीमः, अस्माकं संस्कृते एकं सूत्रमस्ति, अपदं न
साधु अपदम न प्रयुञ्जीत अर्थात कमपि शब्दं यावत् वयं पदं न कुर्मः तावत् वयं तस्य प्रयोगं कर्तुं न शक्नुमः। तर्हि पदमित्युक्ते किम्? अत्र पदमित्युक्ते किं? सुप्तिगन्तं पदम् इति। सुबन्तं तिगन्तं च पदसंज्ञं स्यात् इति। अर्थात सुबन्तं नाम सुप् अन्ते यस्य सः सुबन्तः है ना। तर्हि सुबन्तः इत्युक्ते वयं सरलेन यदि वयामः तर्हि वक्तुं शक्नुमः सुबन्ताः इत्युक्ते शब्दरूपाणि, तिगन्ताः इत्युक्ते धातुरूपाणि इत्युक्ते। तर्हि शब्देषु सारल्यं वयं यदा कौमुदीं पठामः तर्हि सन्धि प्रकरणात् परम् एकं प्रकरणम् आगच्छति, तस्य नाम किमस्ति? षड्लिङ्ग प्रकरणं। षड्लिङ्ग प्रकरणम् अत्र किम् अस्ति? अजन्त शब्दाः पुनश्च हलन्त शब्दाः। अजन्त शब्देषु पुल्लिंग स्त्रीलिंग नपुंसकलिंग, हलन्त शब्देषु पुल्लिंग स्त्रीलिंग नपुंसकलिंग शब्दः। एवं षण्णां प्रकरणम् अस्ति, अतएव षड्लिङ्ग प्रकरणम् इति उच्यते। तर्हि शब्देषु सारल्यम् अत्र अस्माभिः कथं कृतं पश्यामः। अत्र हलन्त शब्दानां प्रयोगमेव वयं न कुर्मः। परम प्राथमिक स्तरे सर्वदा न त्यजामः, नो चेत् विद्वांसः कुप्यन्ति खलु। अरे आप लोगों ने संस्कृत को बिल्कुल सरल बना दी, तथा नास्ति। इदानीं परम प्राथमिक स्तरे हलन्त शब्दानां प्रयोगं वयं न कुर्मः। तर्हि किं कुर्मः? अजन्त शब्दानां प्रयोगं कुर्मः। अजन्त शब्देषु पुल्लिंग शब्दानां स्त्रीलिंग नपुंसकलिंग शब्दानां स्त्रीलिंग शब्दानां प्रयोगः भवति। पुनः अजन्त शब्दस्य व्युत्पत्तिं यदि वयं पश्यामः तर्हि किम्? अजन्त इति पदस्य को अर्थः? अच् अन्ते यस्य सः अजन्तः। अत्र अच् पदेन किं स्वीकर्तव्यं? स्वराः। अचः स्वराः इत्युक्ते अर्थात स्वरान्तः ये शब्दाः सन्ति ते अजन्त शब्दाः भवन्ति। तर्हि कति स्वराः सन्ति? 9 स्वराः। के च ते? अ इ 9 स्वराः सन्ति। किन्तु 9 स्वराणाम् अत्र प्रयोगः नास्ति। अजन्तेषु अपि है ना, हलन्त शब्दाः अस्माभिः त्यक्ताः। अजन्त शब्देषु अपि अकारांत पुल्लिंग शब्दानां प्रयोगः अस्माभिः कर्तव्यः सरल संस्कृत मानके। अकारांत शब्द, अकारांत पुल्लिंग शब्दे यथा देवः, बालकः, वृक्षः इत्यादि। तर्हि सरल मानक संस्कृते अकारांत शब्दानां प्रयोगः प्रायः क्रियते। पुनः नपुंसकलिंग शब्दाः अपि कीदृशाः स्युः? अकारांत नपुंसकलिंग शब्दानां प्रयोगः कदाचित् वारि, वारिणी, वारेणी इत्यादि भी भवति, इकारांत भी भवति। सरल मानक संस्कृते तेषाम् उपयोगं न कुर्मः। यत् तर्हि वारि शब्दस्य स्थाने कस्य प्रयोगं कुर्मः? जल, अकारांत शब्दः अस्ति। तर्हि नपुंसकलिङ्गे अपि अकारांत नपुंसकलिंग शब्दानां प्रयोगः अस्माभिः क्रियते। तर्हि फलं, नगरं, पुष्पम् इति वयं वक्तुं शक्नुमः। पुनः स्त्रीलिङ्गे अपि यद्यपि तत्र बहवः ऊकारान्ताः है न भवन्ति, पुनः किन्तु अत्र अस्माभिः आकारान्तः शब्दः, ईकारान्तः शब्दः। आकारान्त स्त्रीलिंग शब्दाः के? यथा वदन्तु भवन्तः। सीता, लता, माला तादृशः। पुनः ईकारांत शब्दाः के? नदी, देवी, पार्वती, भारती इत्यादि। तर्हि इकार स्त्रीलिंग शब्देपि ईकारान्तः पुनः आकारान्त शब्दानां प्रयोगः अत्र सरल मानक संस्कृते अस्माभिः क्रियते। यदि अकारान्तः नास्ति, कदाचित् कोऽपि शब्दः अकारान्तः नास्ति, तथा तर्हि अकारान्तत्वं साधयितुं शक्यते सरल मानक संस्कृते। कथं?
यथा राजन् शब्द अकारान्तः नास्ति तर्हि वयं किं वक्तुं शक्नुमः महाराजः इति। तर्हि अकारान्तः देवः देवौ देवाः महाराजः महाराजौ महाराजः एवं। तद्वदेव मुनिः शब्द इकारान्तः अस्ति खलु, तर्हि सरलं किं कुर्मः मुनिवरः मुनिवरौ मुनिवराः। तद्वदेव सुहृत् मित्रं नपुंसकलिङ्गे मित्रं मित्रे मित्राणि इत्यपि वक्तुं। वक्षः कथं चलति वक्षः वक्षसि वक्षांसि, किन्तु यदि अकारान्तं कुर्मः तर्हि नपुंसकलिङ्गे वक्षस्थलं वक्षस्थले वक्षस्थलानि इति भवितुमर्हति। तर्हि सरलमानक संस्कृते यदि वयं अत्र परम प्राथमिक स्तरे स्मः तर्हि अनुवादे एतद् ध्यातव्यं सरलता स्यात्, तर्हि एतेषां शब्दानां प्रयोगः स्यात्। पुनः समानार्थक शब्देषु मातृभाषायां प्रसिद्धः शब्दः स्वीकर्तव्यः। प्रायः पश्यतु समानार्थक शब्दाः हस्तिन् करिन् गजः इभः द्विपः वारणः। पश्यतु अस्माकं मातृभाषायाः सदृशः शब्दः अत्र कः अस्ति गजः। तर्हि हस्तिन् इकारान्तः अस्ति न स्वीकुर्मः, नकारान्तः अस्ति न स्वीकुर्मः, करिन् अपि नकारान्तः अस्ति न स्वीकुर्मः। इभः द्विभः द्विपः वारणः, वारणः अस्ति अकारान्त किन्तु प्रसिद्धः नास्ति मातृभाषायाम्। अस्माकं मातृभाषायां प्रसिद्धः अस्ति गजः, गजः शब्दं स्वीकुर्मः, एतस्यापि अत्र अवधानं स्यात्। पुनः जलमुक् अम्बुभृत् जलदः वारिदः मेघः, अत्र मातृभाषायां प्रसिद्धः शब्दः किमस्ति मेघः। तर्हि वयं यावत् शक्यं मेघशब्दस्यैव प्रयोगं कुर्मः। एवं समानार्थक शब्देषु मातृभाषायां प्रसिद्धः शब्दः अस्ति तस्यैव प्रयोगम् अत्र अस्माभिः कर्तव्यः। इतोपि अत्र शब्देषु ध्यातव्यम् एकस्मिन् अर्थे एक एव शब्दः प्रयोक्तव्यः। इत्युक्ते किं न यथा किमपि कस्यापि वयम् अनुवादं कुर्मः तर्हि एवं न स्यात् कुत्रचित् वयम् इभः लिखितं कुत्रचित् वारणः लिखितं कुत्रचित् द्विपः लिखितं, तथा न स्यात्। यदि एकवारं गजस्य कृते गजशब्दस्य प्रयोगः अस्माभिः कृतः तर्हि गजः एव सर्वत्र गजः गज एव स्यात्। अतः अनुवादे तद् ध्यातव्यम् एकस्मिन् अर्थे एकः एव शब्दः प्रयोक्तव्यः। पुनः एकः शब्दः एकस्मिन् अर्थे एव प्रयोक्तव्यः, एतदपि ध्यातव्यम्। यथा हरि शब्दः अस्ति, हरि शब्दस्य अर्थः विष्णुः अपि भवति सूर्यः अपि भवति सिंहः अपि भवति कपिलः अपि भवति अनिलः अपि भवति, किन्तु हरि शब्दस्य अर्थः प्रसिद्धः किमस्ति विष्णु। तर्हि वयं है ना सशङ्खचक्रो हरि अशङ्खचक्रो हरि इति वयं पठितवन्तः। तर्हि हरि शब्दस्य प्रयोगः विष्णु अर्थे एव स्यात्, है ना, अन्यत्र न स्यात्, यतोहि एकस्मिन् अर्थे एव स्यात्। एवं यदि कुर्मः तर्हि शब्देषु वयं किञ्चित् सारल्यं कर्तुं शक्नुमः। अधुना पुरुषेषु सारल्यम् अहं पृच्छामि, कति संस्कृतभाषायां कति पुरुषाः भवन्ति? त्रयः पुरुषाः भवन्ति। के च ते? प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः। उत्तमपुरुषस्य प्रयोगः कुत्र भवति है ना अस्मदर्थे। मध्यमपुरुषस्य प्रयोगः युष्मदर्थे। पुनः प्रथमपुरुषस्य प्रयोगः भिन्नार्थे, है ना, न अस्मदर्थेन युष्मदर्थेन तदतिरिच्यं यत् किमपि अस्ति तस्मिन् अर्थे, है ना, शेषे प्रथमः इति स्यात् कदाचित्। तत्र एवं त्रयः पुरुषाः अत्र संस्कृतभाषायां भवन्ति। अत्र पुरुषेषु सारल्यं कथं भवितुमर्हति? वयं प्रथमपुरुषं पठामः उत्तमपुरुषं पठामः, मध्यमपुरुषम् अत्र त्यक्तुं शक्नुमः। तर्हि कथं त्यक्तुं शक्नुमः? पश्यतु, सः तौ ते त्वं युवां यूयम् अहम् आवां वयम् इति वयं जानीमः। तर्हि मध्यमपुरुषस्य प्रयोगः कथं त्यक्तुं शक्नुमः? तर्हि एकम् अत्र लिखितमस्ति, परमप्राथमिक स्तरे युष्मदर्थे कस्य शब्दस्य प्रयोगः? भवत् शब्दस्य प्रयोगः स्यात्। इत्युक्ते त्वं स्थाने भवान्, युवां स्थाने
भवन्तौ यूयं स्थाने भवन्तः इति शब्दस्य यदि वयं प्रयोगं कुर्मः तर्हि अतीव सरलं भवति। कदापि अरे एवं कथं स्यात्, है ना, मध्यमपुरुषस्य एव लोपः भविष्यति चेत् कथम्, अस्माकं शास्त्रेषु तथा नास्ति, किन्तु तथा न स्यात्। कालिदासादिभिः काव्येषु तथा प्रयोगः कृतः अस्ति, है ना, युष्मदर्थे तत्र भवत् शब्दस्यापि प्रयोगः कृतः अस्ति। अतः मानकम् अस्ति अत्र, अतः वयं युष्मदर्थे भवत् शब्दस्य प्रयोगं कर्तुं शक्नुमः। एवं पुरुषेषु सारल्यम् अस्माभिः कृतं, मध्यमपुरुषे एव अत्र गतः, तर्हि प्रथमपुरुषः उत्तमपुरुषः एव अत्र अवशिष्यते। पुनः वचनेषु सारल्यं कथं कर्तुं शक्नुमः, तर्हि कति वचनानि भवन्ति अस्माकं संस्कृतभाषायां? त्रीणि वचनानि, एकवचनं, द्विवचनं, बहुवचनं, है ना। पुनः एतद् अस्माकं संस्कृतस्य वैशिष्ट्यं यद् अत्र त्रीणि वचनानि हिन्दीभाषायां न भवति, आङ्ग्लभाषायामपि न भवति, है ना, प्रायः 80% भाषासु न भवति द्विवचनं, तर्हि संस्कृतभाषायां द्विवचनं भवति। अत्र द्विवचनस्यापि परिहारं वयं कर्तुं शक्नुमः, है ना। तर्हि कथं, तर्हि तस्य स्थाने किं कर्तुं शक्नुमः, तर्हि तस्य स्थाने यथा बालकौ पठतः इति पदम् अस्ति, तर्हि वयं कथं प्रयोगं कुर्मः अत्र? हाँ, बालकद्वयम् अग्रे किं पठति, पश्यतु, एकवचनस्य प्रयोगः भवति, बालकद्वयं पठत, बालकौ पठतः नापेक्षते, इदानीं तस्य आवश्यकता एव नास्ति, है ना। परम प्राथमिक स्तरे बालके, बालिके, क्षम्यतां, बालिके इति अस्ति, बालिके पठतः इत्यस्मिन् स्थाने वयं किं कर्तुं शक्नुमः? बालिकाद्वयं पठति। पुनः फले पठतः न पठति, फले पततः, फले पततः अत्र किं कर्तुं शक्नुमः? फलद्वयं पतति। एवं द्विवचनस्य स्थाने वयम् एतत् प्रयोगम् अपि कर्तुं शक्नुमः। एवं अत्र भवन्तः द्रष्टुं शक्नुवन्ति, द्विवचनमपि गतं, मध्यमपुरुषः अपि गतम्। अधुना अस्माकं पार्श्वे प्रथमपुरुषस्य एकवचनं बहुवचनं, उत्तमपुरुषस्य एकवचनं बहुवचनम् इत्युक्ते 9 शब्देषु केवलं 4 शब्दाः एव अस्माभिः स्मर्तव्याः। अभवत् सरलं, है ना। पुनः मानकमपि अस्ति, सारल्यमपि अस्ति। एवम् अत्र कर्तुं शक्नुमः। किन्तु कदाचित् प्रश्नः भवति यत् अत्र किं कुर्मः, आवां गच्छावः, आवां गच्छावः अत्र किं कर्तुं शक्नुमः? अहमद्वयं तु न कर्तुं शक्नुमः तर्हि आवां गच्छावः इत्यस्मिन् स्थाने वयं किं कर्तुं शक्नुमः, यदि संस्कृतं सरलसंस्कृतं कुर्मः तर्हि? अहं त्वं एवं न भवति, त्वम् अहम् इति भवति, तर्हि तथापि न भवितुमर्हति, तत्रापि द्विवचनमेव आगच्छति। तर्हि आवां गच्छावः इत्यस्मिन् स्थाने किं कर्तुं शक्नुमः, यदि भवन्तः वदन्ति तर्हि उत्तमम्। अस्तु, चिन्ता नास्ति, आवां पठामः, अतीव सरलं, किमपि नास्ति। आवां पठामः इत्यस्मिन् स्थाने अस्माकं साहित्ये अथवा अस्माकं काव्येषु प्रायः बहुवचनस्य प्रयोगं कृतमस्ति, वयं पठामः या वयं गच्छामः। आवां गच्छावः में हम दोनों जा रहे हैं तो जरूरी नहीं है कि हम 2 ही शब्द द्विवचन का ही प्रयोग करें। महोदय वयं गच्छामः इति वयं वक्तुं शक्नुमः प्रारंभिक स्तरे, तर्हि द्विवचनस्य आवश्यकता एव अत्र नास्ति। पुनः तौ अद्य गमिष्यतः, वे आज जाएंगे, तस्मिन् स्थाने वयं वक्तुं शक्नुमः ते अद्य गमिष्यन्ति इति वयं वक्तुं शक्नुमः। आङ्ग्लभाषायामपि भवति खलु एवमेव, दे आर् गोयिङ्ग्, है ना, दे विल् गो इति वयं तथैव कुर्मः। तर्हि अत्रापि वयं कर्तुं शक्नुमः, है ना। आवां गच्छावः इत्यस्मिन् स्थाने वयं गच्छामः, तौ अद्य गमिष्यत इत्यस्मिन् स्थाने ते अद्य गमिष्यन्ति इति। एवं वचनेषु अपि सारल्यम् अत्र अस्माभिः विहितम्। इदानीं विभक्तिविषये सारल्यं, कति विभक्तयः भवन्ति खलु? 7 विभक्तयः वयं सर्वे जानीमः। तर्हि पंचमी विभक्ति स्थाने वयं किं प्रयोगं कर्तुं शक्नुमः? तः, तः,
तसिल अथवा तसि प्रत्ययस्य प्रयोगं कर्तुं शक्नुमः। यथा ग्रामात् इत्यस्मिन् स्थाने वयं किं कर्तुं शक्नुमः? ग्रामतः। विद्यालयात् विद्यालयतः। अत्र सारल्यम् अपि अस्ति। पश्यतु कथं। ग्राम शब्द ग्रामात् भवति, शाला शब्द किं भवति? शालायाः पंचमी विभक्ति। नदी शब्दे किं भवति? नद्याः इति भवति। किन्तु सारल्येन यदि तः इति पदस्य प्रयोगं कुर्मः तर्हि नदीतः, शालातः, नगरतः, काशीतः तर्हि कुर्मः। किमर्थं न वयं योजयामः? तर्हि अनुवादे एतदपि ध्यातव्यं। कदाचित् पंचमी न भवति चेत् त्यजतु, चिन्ता नास्ति। तः इति पदस्य प्रयोगं कृत्वा वयम् अनुवादं कर्तुं शक्नुमः सारल्येन। अद्य प्रातः काले उद्घाटन समारोहे अपि आचार्य रामकुमार शर्मा महोदय अपि तः पदस्य प्रयोगः कृतः। अतः वयमपि तः इति पदस्य प्रयोगं कुर्मः। अत्र लज्जां न अनुभवामः, सरलम् अस्ति, है ना। वयम् अनुवादं कुर्मः, अनुवादः तादृशः स्यात् येन भावः आगच्छेत् इति। पुनः चतुर्थी विभक्त्याः अपि प्रयोगः अत्र प्रयोगस्यापि परिहारं कर्तुं शक्नुमः। निमित्तार्थे कृते इत्यस्य प्रयोगः ततः पूर्वं षष्ठ्यन्तं पदम् अत्र वयं योजयामः। यथा ग्रामाय इत्यस्मिन् स्थाने ग्रामस्य कृते, विद्यालयाय इत्यस्मिन् स्थाने विद्यालयस्य कृते, शालायै इत्यस्मिन् स्थाने शालायाः कृते, एवं वयं कर्तुं शक्नुमः। स्पष्टम् एतावत्? तर्हि वयं सारांशतः एतत् अवगन्तुं शक्नुमः, है ना। चतुर्थी षष्ठी प्लस कृते, पंचमी सर्वत्र तः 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 इति वयं योजयितुं शक्नुमः। एवं विभक्ति प्रयोगे सारल्यम् अस्माभिः क्रियते। स्पष्टम्? अस्तु, अधुना कालेषु सारल्यं। कति कालाः भवन्ति? त्रयः कालाः। वर्तमानकालः, भूतकालः, भविष्यत्कालः। अत्र भूतकाले प्रायः लङ्लकारस्य प्रयोगः भवति। अपठत्, अपठतम्, अपठन्, अपठः, अपठतम्, अपठत, अपठम्, अपठाव, अपठाम। प्रायः लङ्लकारस्य प्रयोगं कुर्मः। किन्तु अत्र लङ्लकारस्य प्रयोगे किं काठिन्यम् अस्ति? सर्वप्रथमं प्राथमिकानां क्लेशः भवति। ये प्राथमिकजनाः, है ना, ये संभाषणे इदानीं यस्य प्रथमः दिवसः अस्ति अथवा यः प्रारम्भिकस्तरः अस्ति ते क्लेशम् अनुभवन्ति। अथवा कश्चित् नागरिकः अस्ति यः खलु संस्कृतं न जानाति किमपि शब्दरूपं, तस्य कृते क्लेशः भवति। अतः लङ्लकारस्य प्रयोगं वयं न कुर्मः। तर्हि पुनः एकम् उपसर्गसहितधातूनां महान् क्लेशः अस्ति अत्र। यदि वयं लङ्लकारस्य प्रयोगं कुर्मः, करिष्यामः अग्रे, किन्तु प्राथमिक स्तरे कुर्मः तर्हि महान् क्लेशो भवति। कथं भवति अत्र द्रष्टुं शक्नुमः। निर्गम भवन्तः तु सर्वे विद्वांसः, तर्हि भवन्तः कर्तुं शक्नुवन्ति, किन्तु ये प्राथमिकाः भवन्ति तत्र क्लेशः भवति। यथा निर्गम, अत्र किं भविष्यति? लङ्लकारे निर् उपसर्गपूर्वक गम धातु अस्ति, तर्हि लङ्लकारे किं भवितुमर्हति? हाँ, निरगच्छत्। किं भविष्यति? निरगच्छत्। अस्माकमपि किञ्चित् काठिन्यं भवति एव, न केवलं भवताम्, अस्माकं कृते अपि भवति। अत एव तस्य कृते सारल्यं वक्ष्यामि। निश्चि इति शब्दः अस्ति, तस्य लङ्लकारे किं भविष्यति? निश्चिनोति इति लट् लकारे, तर्हि तस्य लङ्लकारे किं भवितुम् अर्हति? निश्चि इति अस्ति। तर्हि एतस्य वयं यदि लङ्लकारे कुर्मः तर्हि काठिन्यम् अस्ति, है ना। अस्य भवति निरचिनोत्। किं भवति? निरचिनोत् इति। तथैव अवगम, अवागच्छत् इति भवति लङ्लकारे। किं भवति? अवागच्छत्। यतोहि लङ्लकारे उपसर्गाणां व्यवस्था कीदृशी अस्ति? पूर्वम् उपसर्गः, अनन्तरं अडागमः, अनन्तरं धातु इति अस्ति खलु। तर्हि तत्र उपसर्ग अकारयोः योजने किञ्चित् काठिन्यम् अनुभूयते प्रारम्भिक स्तरे। अतएव पुनः अवगम, अवागच्छत्, पुनः प्रतिगम, साधु प्रत्यगच्छत्, प्रत्यागच्छत् नहीं, प्रत्यगच्छत् इति भवति।
पुनः अनुगम अन्वगच्छत्, है ना। एवं अस्तु, भवन्तः तु जानन्ति, किन्तु अत्र वयं लङ्लकारस्य कृते रेड् मार्क् दत्तं, न प्रयोगं कुर्मः इदानीं प्रारम्भस्तरे। तर्हि किं सरलाय अत्र सारल्यार्थं वयं क्तवतु प्रत्ययस्य प्रयोगं कुर्मः। कस्य? क्तवतु प्रत्ययस्य, कृदन्त प्रत्ययस्य प्रयोगं कुर्मः क्तवतु। तर्हि अपठत् अपठताम् अपठन्, अपठ अपठतम् अपठत अपठम् अपठाव अपठाम इत्यस्मिन् स्थाने पठितवान् पठितवन्तौ पठितवन्तः। किं सारल्यं महोदय? अत्र सारल्यम् एतदस्ति, अपठत् अपठः अपठन् त्रिषु स्थानेषु वयं कस्य प्रयोगं कर्तुं शक्नुमः? पठितवान् इति, है ना। अत्र त्रिषु स्थानेषु वयं एतस्य प्रयोगं कर्तुं शक्नुमः। त्रिषु स्थानेषु पठितवन्तौ इत्यस्य प्रयोगं कर्तुं शक्नुमः, त्रिषु स्थानेषु पठितवन्तः इत्यस्य प्रयोगं कर्तुं शक्नुमः। अतः अत्र सारल्यमस्ति, किन्तु किञ्चित् काठिन्यमपि अत्र अस्ति। किमस्ति? अत्र लिङ्गानुसारम् अपि कार्यं भवति। अत्र तथा भेदः नास्ति। अत्र बालकः पठति, बालकः अपठत्, बालिका अपठत्, सर्वं भवति, किन्तु अत्र बालकः पठितवान्, बालिका पठितवती इति किञ्चित् भवति। तर्हि स्त्रीलिङ्गे पठितवती पठितवत्यौ पठितवत्यः, नपुंसकलिङ्गे पठितवत् पठितवती पठितवन्ति इत्यपि भवति। किन्तु तथापि अहं वदामि, उपसर्गसहित धातूनाम् अपि सारल्यं कुत्र अस्ति? अत्रैव अस्ति। उपसर्गसहित धातूनां यदि वयं सारल्यं पश्यामः तर्हि क्तवतु प्रत्ययस्य प्रयोगे एव अस्ति। कथं? यथा आगतवान्, सरलं, गतवान् आगतवान्, पश्यतु अतीव सरलं। तथैव प्रतिगम प्रतिगतवान्, अनुगम अनुगतवान्, सरलम् अस्ति। अतः एतस्य प्रयोगं वयं कुर्मः। अवगम अवगतवान्, तत्र अस्माभिर्चिन्तितम्, अरे किं भविष्यति, अवागच्छत् अन्वगच्छत् इति। अत्र चिन्तनस्य आवश्यकता एव नास्ति। एवं कालेषु नाम भूतकाले अपि वयं सारल्यं द्रष्टुं शक्नुमः। निर्गतवान् निर्गतवान् इति भवितुम् अर्हति। एवं कालेषु सारल्यं, पुनः लकार प्रयोगे सारल्यं। कथं लकार प्रयोगे सारल्यम् इति वयं जानीमः। कति लकाराः भवन्ति एकवारं भवन्तः वदन्तु। 10 लकाराः भवन्ति। के भवन्ति क्रमशः वदन्तु। हाँ, किञ्चित् गडबडम् अभवत्, है ना। पश्यतु अत्र लिखितमस्ति, इदानीं दृष्ट्वा वदन्तु एकवारं। लट् लिट् लोट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ्, है ना। एतस्य स्मरणार्थं कश्चित् विधिः अस्ति खलु? कोऽपि जानाति वा? हाँ, वदतु भवान् वदतु महोदय। हाँ, वदतु। हाँ, अस्तु। अस्ति इ उ ऋ ले ए ओ। अस्तु साधु। पश्यतु अतीव सरलम् अस्ति। वयं सर्वे माहेश्वरसूत्रं जानीमः एव। अ इ उ ऋ ऋ ए ओ। तर्हि अ इ उ ऋ नास्ति, हाँ ऋ, पुनः रि भवतु रि भवतु, रि रि ए ओ। एवं पुनः अग्रे तथैव अ इ उ इति। तर्हि एवं यदि वयं कुर्मः तर्हि सरलेन वयं तत्र ध्यातुं शक्नुमः। किन्तु लकाराणां प्रयोगे सारल्यम् इदानीं 10 लकाराः सन्ति इति अहं वदन् अस्मि। लेट् लकारस्य प्रयोगः कुत्र अस्ति? वेदे एव अस्ति। तर्हि 9 लकाराः भवन्ति सामान्यतः, किन्तु 10 लकाराः कथं भवितुम् अर्हन्ति? लिङ्लकारस्य भेदद्वयं, किं विधिलिङ्गः आशीर्लिङ्गश्च। एवं 10 लकाराः एवं भवितुम् अर्हन्ति। लट् लिट् लुट् लृट् लोट् लङ् विधिलिङ् आशीर्लिङ् लुङ् लृङ्, एवं 10 लकाराः भवन्ति। 10 लकारेषु सारल्यं किम् अस्ति? पश्यतु अत्र अहं गणनां कृतवान्, है ना, मैथमेटिक्स किं गणितं कृतवान्। पश्यतु एकं शब्दं एकस्मिन् लकारे कति शब्दाः भवन्ति? 9 शब्दाः। तर्हि 10 लकारेषु कति भवन्ति? 90। पुनः
डुक्रियकरणे एतादृशी यदि धातु स्यात् तर्हि परस्मैपदी अपि भवति आत्मनेपदी अपि भवति। तर्हि 90 अत्र 90 अत्र तर्हि कति भवन्ति 80+100। ओहो, बहूनि अत्र रूपाणि भवन्ति, अतीव काठिन्यमस्ति। तर्हि सारल्यं किमस्ति तदत्र वयं पश्यामः। कदाचित् भवन्तः वदन्तु महोदय भवान् एव पाठितवान् मध्यमपुरुषस्य द्विवचनस्य प्रयोगं न कुर्मः। तर्हि यदि मध्यमपुरुषस्य द्विवचनस्य प्रयोगं यदि न कुर्मः तथा कति भवितुम् अर्हन्ति वदन्तु इदानीं भवतां कृते। यदि मध्यमपुरुषस्य एतेषु मध्यमपुरुषस्य पुनः द्विवचनस्य प्रयोगं यदि न कुर्मः तर्हि कति रूपाणि अस्माभिः स्मर्तव्यानि सन्ति। न न न न न तथा नास्ति। तर्हि परस्मैपदी कति भविष्यन्ति, आत्मनेपदी कति भविष्यन्ति? हाँ वदतु वदतु, कश्चित् वदतु। हाँ 40 परिस्मैपदी पुनः 40 आत्मनेपदी खलु। तत्र 9 आसीत्, 1 2 3 4 5 6 7 8 9 9 आसीत्। तर्हि 90 इदानीं 9 नास्ति, 4 एव है न। 1 2 उत्तमपुरुषे 1 2 आहत्य 4 शब्दाः सन्ति। तर्हि तस्य दशेषु यदि कुर्मः तथापि अत्र 40 परस्मैपदी 40 आत्मनेपदी भवितुमर्हति। किन्तु तथा न कुर्मः वयम्। अत्र सरल संस्कृते केचन लकाराः वयं परिहर्तुं शक्नुमः। कथं पश्यन्तु, वर्तमानार्थे कः लकारः प्रयुज्यते अस्माभिः? लट् लकारः। एतस्य परिहारं वयं न कर्तुं शक्नुमः, कदापि स्वप्नेपि न कुर्वन्तु, चिन्ता नास्ति है ना। लट् लकारस्य प्रयोगः अस्ति एव। पुनः भूतकालार्थे कति लकाराः भवन्ति वदन्तु? भूतकालार्थे कति लकाराः? लङ् लकारः, पुनः लिट् लकारः, लुङ् लकारः। साधु, 3 लकाराः प्रयुज्यन्ते। लङ् लकारः, लुङ् लकारः, लिट् लकारश्च 3 लकाराः प्रयुज्यन्ते। किं वयम् अत्र 3 लकारेषु कस्य लकारस्य प्रयोगं कुर्मः वदन्तु? लङ् लकारस्य। इदानीमेव अहम् उक्तवान् लङ् लकारस्य प्रयोगं न करिष्यामः, केवलं तवतु प्रत्ययस्य। इत्युक्ते भूतकालार्थे वयं 3 लकारान् त्यजामः खलु। अस्माकं पार्श्वे अस्ति तवतु प्रत्यय प्रयोगः, अतः 3 लकाराः गताः, अत्र नावश्यकता। पुनः भविष्यत् अर्थे के लकाराः? लिट् लकारः, पुनः लुट् लकारः। लिट् लकारः, लुट् लकारः। अत्र कस्य लकारस्य प्रयोगं कर्तुं शक्नुमः वयं? लिट् लकारस्य। तर्हि लिट् लकारस्य प्रयोगम् अत्र वयं कुर्मः एव, चिन्ता नास्ति। पुनः प्रार्थनादिकाय यदि प्रार्थनादि वयं कुर्मः तर्हि लोट् लकारस्य प्रयोगम् अत्र विधीयते। पुनश्च यदि विद्यार्थं बोधयितुं यदि विधि इत्यादिकं, वस्तुतः विधिनिमन्त्रणा मन्त्रणादिष्ट सम्प्रश्न प्रार्थनेषु लिङ् विधिलिङ् लकारस्य प्रयोगः तत्र भवति। पुनः लोट् च इत्युक्ते विद्यादिषु अर्थेषु एव लोट् लकारस्यापि प्रयोगः भवति। अतः प्रार्थनादिषु वयं लोट् लकारस्य, विद्यादिषु वयं विधिलिङ् लकारस्य प्रयोगं कर्तुं शक्नुमः। एवं वयं वक्तुं शक्नुमः यत् 10 लकारेषु वयं केवलं 4 लकाराणां प्रयोगम् अत्र वयं कर्तुं शक्नुमः। अत्र सारल्यं भवति। एवं 10 लकारेषु अत्र भवन्तः द्रष्टुं शक्नुवन्ति लट्, लिट्, लोट्, विधिलिङ्, एवं 4 लकाराः अत्र सन्ति। तर्हि अत्र प्रश्नः भवति महोदय आशीर्लिङ् लकारस्य किं कुर्मः? तर्हि वयम् आशीर्लिङ् लकारस्य स्थाने विधिलिङ् लकारस्य प्रयोगं कर्तुं शक्नुमः, अथवा लोट् लकारस्यापि प्रयोगं कर्तुं शक्नुमः। स्वस्ति भूयात्, स्वस्तिः भवेत् इत्यपि वक्तुं शक्नुमः। ऋषयः स्वस्ति क्रियासुः, ऋषयः स्वस्ति कुर्वन्तु इत्यपि वक्तुं शक्नुमः। इत्युक्ते आशीर्लिङ् लकारस्य स्थाने विधिलिङ् लकारस्य प्रयोगं कर्तुं शक्नुमः, अथवा लोट् लकारस्यापि वयं कर्तुं शक्नुमः। एवं आशीर्लिङ् लकारस्य आवश्यकता नास्ति। पुनः लिङ् लकारस्य प्रयोगः भवन्तः जानन्ति। लिङ् लकारस्य प्रयोगः कुत्र भवति? सूत्रमस्ति, कश्चित् कोऽपि जानाति? लिङ् निमित्ते लिङ् क्रियातिपत्तौ इति, अर्थात्
यत्र यदा यथा वयम् आङ्ग्लभाषायां वदामः कंडीशनल सेंटेंस भवति यत्र, तथा संस्कृतभाषायां यदि कंडीशनल सेंटेंस भवति तत्र तर्हि वयं लिङ् लकारस्य प्रयोगं कुर्मः, है ना। यदि ऐसा होगा तो ऐसा होगा इति, तर्हि तत्र लिङ् लकारस्य प्रयोगः भवति। आचार्य यदि वयं लिङ् लकारम् एव परिहरामः तर्हि तस्मिन् स्थाने किं कुर्मः, तर्हि तस्मिन् स्थाने अपि वयं विधिलिङ् लकारस्य प्रयोगं कर्तुं शक्नुमः। कथं, है ना, उदाहरणेन दर्शयामि। यदि भवान आगमिष्यत् तर्हि अहं धनम अदास्यम्, यदि तुम आओगे तो मैं धन दूंगा, कंडीशनल सेंटेंस, तर्हि तस्मिन् स्थाने वयं विधिलिङ् लकारस्य प्रयोगं कुर्मः, सरलता अस्ति खलु। यदि भवान आगच्छेत् तर्हि धनं दद्याम् इति सरलमस्ति, तर्हि किमर्थं वयं तस्य प्रयोगं कुर्मः। अतः एव लिङ् लकारस्यापि प्रयोगम् अत्र वयं त्यक्तुं शक्नुमः। पुनः कदाचित् वदन्ति विद्वांसः, तव तु प्रत्यान्तरूपेण सह अस धातोः विधिलिङ् लकारस्य प्रयोगेण अपि लिङ् लकारस्य आशयं वक्तुं शक्नुमः। कथं, यदि भवान आगतवान स्यात्, हम लिङ् लकार के स्थान पर ऐसा भी प्रयोग कर सकते हैं। कथं, यदि भवान आगतवान, अत्र तव तु प्रत्यय अपि अस्ति, अस धातोः विधिलिङ् लकारस्यापि प्रयोगः अस्ति, एवमपि वयं लिङ् लकारस्य स्थाने प्रयोगं कर्तुं शक्नुमः। वयं तव तु प्रत्ययस्य प्रयोगं जानीमः, वयं अस् धातोः प्रयोगमपि जानीमः, तर्हि एवं वक्तुं शक्नुमः, यदि भवान आगतवान स्यात् तर्हि अहं धनं दत्तवान स्याम्, यदि तुम आते तो मैं धन देता, ऐसा कंडीशनल सेंटेंस लिङ् लकारे वयं कर्तुं शक्नुमः। एवं लकार प्रयोगे सारल्यम् अस्माभिः दृष्टं। तर्हि अधुना अस्माकं पार्श्वे 10 लकाराः न सन्ति, केवलं 4 लकाराः सन्ति। एकस्मिन् लकारे 4 एव शब्दाः सन्ति, चतुर्षु लकारेषु केवलं 16 रूपाणि सन्ति। 16 रूपैः पुनः कृदन्त, भूतकालार्थे कृदन्त रूपैः एवं समस्त व्यवहारं वयं साधयितुम् अत्र शक्नुमः। अत्र लकारेषु सारल्यम् एवं वयं द्रष्टुं शक्नुमः। धातूनां प्रयोगे सारल्यं कथं भवति इत्यपि अत्र वयं पश्यामः। धातूनां प्रयोगे सारल्यता कथमस्ति, 10 गणाः सन्ति, है ना, यथा भवन्तः जानन्ति 10 गणाः। एकवारं वदन्तु गणानां नामानि शीघ्रं। भवादिगणः, अदादिगणः, ज्योत्यादिगणः, दिवादिगणः, स्वादिगणः, तुदादिगणः, रुधादिगणः, तनादिगणः, क्रियादिगणः, चुरादिगणश्च। एवं 10 गणाः सन्ति। 10 गणेषु अहं पृच्छामि, प्रायः द्विधा विभागः अस्ति। परस्मैपदी धातवः पुनश्च आत्मनेपदी धातवः। पुनः अत्र एतेषु गणेषु संस्कृत व्याकरणे प्रायः 2,000 धातवः सन्ति खलु। कति धातवः सन्ति? 2,000। यदि कश्चित् प्राथमिकः आगच्छेत्, यदि तं वदामः तुम यदि संस्कृत पढ़ना चाहते हो तो तुमको कम से कम 2000 धातु रूप याद करने पड़ेंगे, स तत्रैव मूर्छितो भूत्वा तत्रैव मूर्छितः भविष्यति। अरे भो, एतादृशी कठिनता अस्ति सरले संस्कृते, अहं तु न पठामि, न पठिष्यामि। तर्हि सारल्यं किं कुर्मः? पश्यतु, परम प्राथमिक स्तरे 10 गणेषु केवलं 4 गणान् स्वीकुर्मः। 10 गणानां प्रयोगं न कुर्मः, केवलं 4 गणाः ये सन्ति तान् 4 गणान् एव अत्र प्रयोगं कुर्मः। किं, कथं? पश्यतु, भवादिगणं स्वीकुर्मः, अदादिं त्यजतु, ज्योत्यादिं त्यजतु, दिवादिं स्वीकुर्मः, स्वादिगणमपि त्यजतु, तस्यापि आवश्यकता नास्ति। पुनः तुदादिं स्वीकुर्मः, चुरादिगणं स्वीकुर्मः। यतोहि एतेषां रूपाणि समानं चलति। भवादि भवति, भवता, भवन्ति, दिव्यति, दिव्यता, दिव्यन्ति, तुदति, तुदता, तुदन्ति, चोरयति, चोरयत, चोरयन्ति, समानमेव अस्ति। अत्र विकरणं यदस्ति तत् समानमस्ति, अतः सरलता अस्ति, चिन्ता नास्ति। किन्तु अन्येषु विकरणस्य भिन्नता अस्ति, अतः भिन्न भिन्न रूपाणि भवन्ति खलु, है ना। अतः भिन्न भिन्न रूपत्वं तत्र भवति। अतः अत्र समान विकरणम् अस्ति, अतः सारल्यम् अस्ति। पश्यतु, परस्मैपद, तत्र धातु परस्मैपद अपि भवति, आत्मनेपदे अपि भवति, किन्तु वयम् इदानीम् आत्मनेपदी धातून् त्यजामः।
केवलं परस्मैपदी धातवः सन्ति तान् एव यदि वयं पठामः तर्हि अस्माकं कार्यं भविष्यति। आत्मनेपदी धातवः अत्र रेड् मार्क् कृतम् अस्माभिः, न पठनीयं प्रारम्भिक स्तरे। प्रायः 2000 धातवः भवन्ति, किन्तु यदि वयम् अत्र किञ्चित् संकुचं कुर्मः तर्हि किम् अत्र भवितुम् अर्हति। अहं दृष्टवान्, एकवारम् अहम् इंग्लिश स्पीकिंग कोर्स पठितुं गतवान्। तत्र किं कुर्वन्ति ते, भवान् यदि इंग्लिश वक्तुम् इच्छति तर्हि केवलं 500 शब्दाः सन्ति खलु, तान् रटतु, भवान् सम्यक्तया आङ्ग्लभाषां ज्ञास्यति इति। किं वदन्ति, केवल 500 शब्द आपको बोलने हैं, आपको मीनिंग 500 मीनिंग याद, 500 शब्दों को याद करना, उसके अलावा कुछ नहीं करना। अहम् अतीव प्रसन्नः अभवम्। अनन्तरम् अहं दृष्टवान् केवलं 500 तत्र आङ्ग्लशब्दानां प्रयोगैः वयम् आङ्ग्लभाषां वक्तुं शक्नुमः, तत्र चिन्ता नास्ति। तथैव किमर्थं वयं 2000 धातून् पठामः खलु, अस्माकं पार्श्वे अपि तादृशी ट्रिक् अस्ति खलु। तर्हि वयमपि केवलं 2000 स्थाने किं कर्तुं शक्नुमः, केवलं 40 अथवा 50 धातून् स्वीकृत्य वयं संस्कृतं पठितुं शक्नुमः, नास्ति भीतिः अत्र कापि। तर्हि कथं पश्यामः, भवादिगणतः प्रायः 900 तत्र 900 तत्र धातवः सन्ति, तेषु केचन एव धातवः वयं स्वीकुर्मः। पश्यतु के सन्ति। भवति, एकवारं वदन्तु सर्वे, भवति, अग्रे भवन्तः वदन्तु। अर्चति, गच्छति। अरे भो, भवन्तः किं लज्जाम् अनुभवन्ति तत्र वचने? एवं वा, अत्र किमपि कर्तुं न शक्नोमि। अत्र करोमि, हाँ एवं, हाँ अत्र भवितुमर्हति। हाँ वदतु, भवती वदन्तु शीघ्रं किञ्चित्। दशति। एवं अत्र केवलं केचन भवादिगणतः एवं अस्माभिः स्वीकृतं। भो ओ इतोपि अस्ति किञ्चित् अग्रे। भवादिगणतः एकम् इतोपि अवशिष्टं वदति इति, है ना। पुनः तुदादिगणतः यदि वयं स्वीकुर्मः तर्हि किं किम् अस्ति वदन्तु। मिलति, लिखति, पृच्छति, प्रविशति। पुनः चुरादिगणतः यदि वयं स्वीकुर्मः तर्हि किम् अस्ति अस्माकं पार्श्वे। गणयति। पश्यतु, यदि एतेषां धातूनां यदि वयं प्रयोगं कुर्मः, पश्यतु भवादिगणः अपि अस्ति, तुदादिगणः अपि अस्ति, चुरादिगणः अपि अस्ति। एवम् अत्र भवादिगणतः 24, तुदादिगणतः 4, चुरादिगणतः 7। एवं कति धातवः अभवन्, केवलं 35। कति 35 धातुभिः अस्माकं कार्यं भवितुम् अर्हति। इतोपि अदादिगणं सर्वथा न त्यजामः, केवलम् अदादिगणत अस् भुवि इत्यस्मिन् अर्थे अस् धातोः अवश्यं सर्वत्र प्रयुज्यते। अस्ति, स्त, सन्ति इति। तर्हि अस् धातोः प्रयोगं वयं कर्तुं शक्नुमः। पुनः रुद् धातोः रुदिर् अश्रु विमोचने रोद् इति इत्यादि अस्माभिः स्मर्तव्यं। जुहोत्यादिगणतः केवलं ददाति, दत्तः, ददति तदेव स्वीकुर्मः। स्वादिगणतः आप्नोति, अस्य प्रयोगः अस्माकं सरलमानके भवत्येव। तनादिगणतः करोति, कुरुतः, कुर्वन्ति बहु प्रयोगः अस्ति अत्रापि। क्रियादिगणतः क्रीणाति इत्यस्य प्रयोगं वयं पठामः। गृह्णाति, जानाति इति केवलं। तर्हि अस्यापि यदि वयं पश्यामः 35 तत्र आसन्, 8 अत्र अभवन्, तर्हि आहत्य केवलं 43 धातवः सन्ति। पश्यतु, तत्र तु 500 शब्दाः आसन् आङ्ग्लभाषायाम्, अस्माकं पार्श्वे केवलं 43 तत्र धातवः सन्ति। यदि एतान् शब्दान् स्मरामः चेत् अस्माकं सारल्यं भवति। इतोपि बहवः धातवः सन्ति, तेषामपि सरलीकरणम् अत्र भवितुम् अर्हति। पश्यतु, अन्येषां महत्त्वपूर्णान् धातूनां प्रयोगे किं कुर्मः, किञ्चित् तत्र सारल्यं कुर्मः। ल्युट् प्रत्यान्तरूपेण सह करोति इत्यस्य प्रयोगेन वयं सारल्यं कर्तुं शक्नुमः। कथं,
मास्तु आवश्यकता वन्दते वन्देते वन्दन्ते किमर्थं सरलं कुर्मः किं कुर्मः वन्दनं करोति इति पुनः यतते न यत्नं करोति पश्यतु आत्मनेपदस्य आवश्यकता परिहारः कथं भवति इति अहं वदन्नस्मि यतते यत्नं करोति मथनाति अथवा मन्थति मंथनं करोति इति श्लाघते श्लाघनं करोति जल्पति जल्पनं करोति एवं ल्युट् प्रत्यान्तेन सह यदि वयं करोति इति पदस्य प्रयोगं कुर्मः तर्हि इतोपि अस्माकं सारल्यं भवितुम् अर्हति एवं एते शब्दाः सन्ति तेन वयं यथा प्रार्थ्यते प्रार्थनं करोति पुष्णाति किमर्थं पोषणं करोति इति सरलम् किमर्थं वदन्नस्मि एतत् सर्वं यतोहि इदानीम् अस्माकम् अनुवादस्य प्रशिक्षणं भविष्यति तत्र कठिनशब्दानां प्रयोगं न कुर्वन्तु इति अस्माकम् अत्र आचार्याणां प्रायः एतदेव भविष्यति यावत् शक्यं सरलम् एव अस्माकं संस्कृतं स्यात् इति अस्माकं प्रयोजनम् अस्ति एवं यदि एतान् शब्दान् यदि पश्यामः तर्हि 24 शब्दाः अत्र सन्ति एवमेव इतोपि यदि महत्वपूर्ण धातवः सन्ति तर्हि क्त प्रत्यान्तेन रूपेण सह भवति इत्यस्य प्रयोगेण अपि वयं कर्तुं शक्नुमः कथं पश्यन्तु फलति इत्यस्मिन् स्थाने वयं फलितः भवति बिभेति न भीतः भवति पुष्यति है ना पुष्पितः भवति खिद्यते किमर्थम् आत्मनेपदं खिन्नः भवति एवं है ना शुष्कः भवति तुष्टः भवति क्रुद्धः भवति सिद्धः भवति एवं सारल्येन अत्र वयं पठितुं शक्नुमः पुनः एतत् अभवत् परम प्राथमिक सरल संस्कृत अल्प प्रगत किंचित द्वितीय स्तरः भवति अल्प प्रगत स्तरः अस्मिन् स्तरे किंचित अग्रे चलामः वयं किं सरल मानक संस्कृते द्वितीय स्तरः भवति अल्प प्रगत स्तरः अत्र किं भवति विधिलिंग लकारस्य प्रयोग पश्यतु तत्र परम प्राथमिक स्तरे विधिलिंग लकारस्य आवश्यकता नास्ति तत्र लट् लकारस्य पुनः लिट् लकारस्य पुनः लोट् लकारस्य एव केवलं लकारत्रयमेव अधुना विधिलिंग लकारस्य प्रयोग अल्प प्रगत स्तरे विधिलिंग लकारस्य प्रयोगः प्रारभ्यते एवं अजन्तेषु तत्र वयं केवलं अकारान्त शब्दान् दृष्टवन्तः किंचित् अस्माकं स्तरः वर्धते तर्हि वयम् अत्र किं किं कर्तुं शक्नुमः ऋकारान्त पुल्लिङ्गः यथा हरि ऋकारान्त पुल्लिङ्ग यथा वदन्तु हाँ पितृशब्दः अस्ति है ना कर्तृशब्दः अस्ति तथा ऋकारान्त स्त्रीलिंग शब्द अपि यथा मातृ है ना इत्यादिकं भवति इकारान्त उकारान्तौ पुंसि स्त्रियां च इकारान्त पुंसि यथा हरिः उकारान्त पुंसि यथा गुरु उकारान्त पुंसि गुरु इकारान्त न भवतु इकारान्त स्त्रीलिंगे यथा मति शब्दः इदानीम् आगच्छति उकारान्त स्त्रीलिंगे यथा मधु स्त्रीलिंगे दीर्घ उकारं न लघु ह्रस्व अस्ति वा हाँ धेनुः साधु स्त्रीलिंग है ना धेनु साधु सम्यक् पुनः पश्यतु एतावत् इदानीम् अस्माकं स्तरः वर्धते हलन्तेषु केवलं तकारान्तस्य प्रयोगः वयं स्वीकर्तुं शक्नुमः भूभृत् है ना इत्यादिकं प्रयोगः भवति खलु पुनः शत्रान्त क्षत्रि प्रत्यान्तः शानच् प्रत्यान्तयोः प्रथमा विभक्तौ प्रयोगः है ना यथा पठन् पठन्तौ पठन्तः गच्छन् गच्छन्तौ गच्छन्तः इत्यादिकं रूपम् अत्र कर्तुं शक्नुमः पुनः यथा वयं पठितवन्तः लकार प्रथमे चतुर्थे षष्ठे दशमे च गणे तर्हि अंतर्भूतानां तत्र 20-30 धातूनाम् अपि प्रयोगः अत्र वर्धते किंचित् स्तरः वर्धते अतः शब्दानां प्रयोगः अपि अत्र वर्धते एवं इतोपि प्रगतस्तरः भवति खलु अन्तिमस्तरः अत्र शिष्टानां षट् गणानाम् अपि परिचयः अत्र क्रियते कार्यते च पुनः विद्यार्थे विधि अर्थे तव्यत् अनियर प्रत्ययोः प्रयोगः अत्र भवति पुनः युष्मत् शब्दः अत्र आगच्छति अस्मिन् स्तरे है ना यतः कोऽपि एवं न वक्तुं शक्नोति महोदय भवान् युष्मत् शब्दस्य प्रयोगं त्यक्तवान् न परम प्राथमिक स्तरे वयं
त्यक्तवान्, किन्तु अग्रे अग्रिमस्तरे स्वीकृतं। मध्यमपुरुषः अपि अस्ति, अत्र द्विवचनम् अपि अत्र अस्ति, इत्यादीनां परिचयः अपि अत्र भविष्यति। पुनः लघूनां वाक्यानां प्रयोगः अत्र भवति। कर्तरि प्रयोगस्य आधिक्येन उपयोगः स्यात्, पुनः कर्मणि अपि अत्र भवति। कर्मणि प्रायः सरलमानकसंस्कृते न प्रयुज्यते। अन्वयानुसारेण वाक्यप्रयोगः कर्तव्यः, है ना, यथा अन्वयः भवति तथैव भवति। पुनः समासरहितानाम् अल्पसमासानां प्रयोगः। सरलमानकसंस्कृते समासरहितानां प्रयोगः एव स्यात्, है ना, दीर्घ समासानां प्रयोगः न स्यात्, अल्पसमासानाम् एव प्रयोगः स्यात्। एवं प्रगतस्तरः अस्माकं सरलमानकसंस्कृतस्य अत्र वर्तते। अन्तिम सोपानम् अस्ति सरलमानकसंस्कृतस्य आवश्यकता का। किमर्थं वयं सरलमानकसंस्कृतं पठामः, है ना, किमर्थं सरलमानकसंस्कृतस्य आवश्यकता का वर्तते। अत्र वयं सर्वे सम्भूय किमर्थं सरलमानकसंस्कृतं पठामः, तदर्थं कानिचित् प्रयोजनानि अत्र मया लिखितानि, भवन्तः पश्यन्तु। सर्वप्रथमं प्रयोजनम् अस्ति लोकव्यवहारः। प्रायः जनाः बिभ्यति संस्कृतेन, ओहो संस्कृतम् अस्ति, वयं तु संस्कृतं न जानीमः, न वक्तुं शक्नुमः। तस्य भयस्य निवारणार्थं सरलमानकसंस्कृतस्य आवश्यकता अस्ति अधुना। यदि कठिनं संस्कृतं वदामः तर्हि जनाः संस्कृतं श्रुत्वा एव पलायन्ते। अतएव लोकव्यवहारे यदि अस्माकं संस्कृतम् आगच्छेत्, मुख्यप्रयोजनम् एतदेव अस्ति, है ना, पुनः लोकव्यवहारे संस्कृतम् आगच्छेत्, लोकव्यवहारे संस्कृतं भवेदेव। द्वितीयं प्रयोजनम् अस्ति शिक्षणे माध्यमं। यदि वयं सरलसंस्कृतेन छात्रान् पाठयिष्यामः तर्हि छात्राः सहजतया विषयम् अवगन्तुं शक्नोति। यदि वयं कठिनं संस्कृतं वदामः अथवा प्रौढसंस्कृतं वदामः तर्हि सः विषयमपि न ज्ञास्यते, भाषामपि न ज्ञास्यते। अतएव शिक्षणे माध्यमं स्यात्, अतएव सरलमानकसंस्कृतस्य आवश्यकता अस्ति। पुनः तृतीयं मुख्यप्रयोजनद्वयमेव अस्ति, है ना, लोकव्यवहारे अस्माकं समेषाम् एतदेव प्रयोजनमस्ति। लोकव्यवहारे संस्कृतम् आगच्छेत्, पुनः यत्र कुत्रापि वयं पठामः अथवा पाठयामः तत्रापि संस्कृतस्य प्रयोगः भवेत्। एतदर्थं सरलमानकसंस्कृतस्य ज्ञानम् अस्माकं भवेदेव, तस्यैव पाठ्यक्रमं वयम् अनुसरामः। तृतीयं प्रयोजनम् अस्ति प्रसारः। किमर्थं वयं सरलमानकसंस्कृतं पठामः, यतोहि तस्य प्रसारः भवति। अहं विगतदिवसेषु तत्र किं भवति, सोशल मीडिया मध्ये किं भवति, एकम् इंस्टाग्राम भवति, इंस्टाग्राम मध्ये अहं नीतिवाक्यानि प्रेषितवान्, पुनः सरलमानकसंस्कृतदृष्ट्या प्रेषितवान्। तर्हि ये संस्कृतं न जानन्ति खलु तेपि उक्तवन्तः, अरे भाई बहु सम्यक्, भवान् सम्यक् तत्र बोधितवान् इति। अहं चिन्तितवान् भवान् तु संस्कृतं न जानाति, तर्हि कथं, अरे इतनी सरल भाषा बोली आपने, कि मजा आ गया सुन करके। तर्हि एवं वदन्ति। अहं ग्रामे गतवान् अस्मिन् समये, तत्र जनाः उक्तवन्तः। तर्हि यदि वयं संस्कृतस्य प्रसारं कर्तुम् इच्छामः, फेसबुक इंस्टाग्राम इत्यत्र संस्कृतस्य प्रयोगं कर्तुम् इच्छामः तर्हि सरलसंस्कृतस्य प्रयोगं कुर्मः, तेन लाभः एव भवति। प्रसाराय संस्कृतस्य आवश्यकता। पाठ्यपुस्तकस्य निर्माणं, है ना, यदि वयं पाठ्यपुस्तकानां निर्माणं, यथा अस्माकम् उद्देश्यमस्ति अस्याः कार्यशालायाः अनुवादं कुर्मः, अनन्तरं पाठ्यपुस्तकानां निर्माणम् अपि कुर्मः। साइंस बुक संस्कृतभाषा, गणितस्य पुस्तकं संस्कृतभाषायाम्, आयुर्वेदस्य पुस्तकं संस्कृतभाषा। तर्हि पाठ्यपुस्तकस्य निर्माणं कथं भविष्यति, सरलमानकसंस्कृतेनैव भविष्यति। पुनः पंचमः उद्देश्यः, प्रयोजनं, यदर्थं वयम् अत्र सर्वे समवेताः, किं, भाषानुवादः। यदि कश्चित् बंगाली अस्ति तर्हि बांग्लातः संस्कृतानुवादं करोति सरलमानकसंस्कृतेन, तर्हि बहु सम्यक् भवति। तर्हि भाषानुवादः स्यात् अस्माकं सरलमानकसंस्कृतेन, अतएव सरलमानकसंस्कृतं पठामः। पुनः षष्ठः साहित्यसमृद्धिः। कस्याः अपि भाषायाः वैभवं तस्याः साहित्येन ज्ञायते। संस्कृतस्य साहित्यस्य अभिवृद्धिः कथं भविष्यति, यदि वयं सरलमानकसंस्कृतेन तस्य साहित्यस्य समृद्धिं कुर्मः।
अतः वयं सर्वे सरलमानकसंस्कृतेन यदि साहित्यं लिखामः, अनुवादं कुर्मः तर्हि साहित्यसमृद्धिः भवति। अन्तिमप्रयोगः मास्तु, षट् एव साहित्यसमृद्धिः अस्तु, अन्तिममेव प्रयोजनं। षट् प्रयोजनानि अत्र सन्ति, एतदर्थं वयं सरलमानकसंस्कृतं पठामः। अस्तु, अद्य एतावदेव। सरलमानकसंस्कृतस्य आवश्यकता का, पुनः सरलमानकसंस्कृतस्य परिचयं पठित्वा वयं सरलमानकसंस्कृतेनैव व्यवहारं कुर्मः। नमो नमः। अधुना समयः आचार्य 6:00 अभवत् न? अस्तु, अत्र अधीतविषयेषु यदि कश्चित् प्रश्नः अस्ति अथवा किमपि चर्चयितव्यं तर्हि भवन्तः वक्तुं शक्नुवन्ति, नो चेत् गच्छामः। आम्, अस्तु, यथा संयोजक महोदय वदति आदिशति तथैव तथा यथा अत्र व्यवस्था। पीपीटी अपेक्षते वा? अस्तु, यावत् शक्यं तत्र अहं तत्र योजयामि, चिन्ता नास्ति। अग्रिमकार्यक्रमं प्रमोद महोदय भविष्यति। अत्र अस्माकं प्रार्थनाम् उर्वीकृत्य डॉक्टर राकेश जैन वर्याः अस्मान् बहु उपकृतवन्तः सन्ति। सुदीर्घकालं यावत् एतैः कक्षा स्वीकृता, अतः आचार्येभ्यः वयं हार्दान् धन्यवादान् संसूचयामः। तथैव अस्माकं बाह्याः विशेषज्ञास्तु प्रातःकालात् यथा भवन्तः उपविशन्ति तथैव तेपि भवद्भिः सह उपविष्टाः भवन्ति। अतः भवन्तः एव बहु कार्यं कुर्वन्ति, बहु शृण्वन्ति इति नास्ति, एतेपि तथैव भवद्भिः सह समवेताः भूत्वा शृण्वन्तः भवन्ति, प्रतिभागं कुर्वन्तः सन्ति। अतः एतेषां कृतेपि वयं विशेषरूपेण धन्यवादान् ज्ञापयामः। इतोपि अस्माकं न समाप्तमस्ति। अत्र झटिति गन्तव्यमिति नास्ति। आचार्य किम् उक्तम्, अत्र आगताः इत्युक्ते कारागृहे पतिताः इत्येव चिन्तनीयम्। तर्हि वयं किञ्चित् 5 निमेषं यावत् गत्वा झटिति 5 निमेषेषु पुनः प्रत्यागच्छामः। अधुना गन्तुं शक्नुवन्ति, 5 निमेषात् परं पुनः आगन्तव्यं, पुनः कक्षा भविष्यति। झटिति गत्वा आगच्छन्तु।